శ్రీగురుభ్యో నమః. హరి ఓం. ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణస్పతాః శృण्वन्नोतिभिः सेदसादनम् प्रणो देवी सरस्वती वाचभिर्वाजिनीवते धीनामभित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम्. ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु. ओम शांति शांति शांति. नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं रसं वच्मे सत्यं वच्मे अवत्वं माम् अववक्तारम् अवशोधारम् अवधातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चादात् अवपुरस्तात् अवोत्तरात् अवदक्षिणात् अवचोर्ध्वात् अवाधरात् सर्वतो मां पाहि पाहि समन्तात्. त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठते सर्वं जगदिदं त्वयि लयमेष्यते सर्वं जगदिदं त्वयि प्रत्येति. त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सुवरोन् गणाधीं पूर्वमुच्चार्य वर्णाधीं तदनन्तरम् अनुस्वारः परतरः तुलसितम् तारेण रुद्धम् एतत्तव मनुस्वरूपम् गकारः पूर्वरूपम् अधारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् अधः सन्धानम् असंहिता सन्धिः सैषा गणेशविद्या गणकर्षि निःश्रुद्गायत्रे छन्दः गणपतिर्देवता. ॐ गं गणपतये नमः. एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्. एकदन्तं चतुर्हस्तं
आशमन्कुशधारिणं रथं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुबोधितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च षष्ठ्यादो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः ॐ हर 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 ॐ नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्घाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः आर्ह्याय च भार्याय च नमः प्रथरणाय चोत्तरणाय च नमः आचार्याय च लाभ्याय च नमः षष्भ्याय च सैन्याय च नमः सिखत्याय च प्रवाख्याय च ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् सञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे श्रेयमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संभिश्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे ह्रीरं च मे लयश्च मरुतं च मे अमृतं च मे यक्ष्मं च मे नामयश्च मे देवादुश्च मे दीर्घायुध्वं च मे नमित्तं च मे भयं च मे सुखं च मे शयनं च मे सूषा च मे सुधिनं च मे ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधेतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ओम् लंबोदरा जय गजानन लंबोदरा जय गजानन लंबोदरा जय गजानन लंबोदरा जय गजानन हे पार्वती नंदन परमदयागन पार्वती नंदन
बोलो जय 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 परमेश्वरा। गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वरा। गुरुदेवा देवा सत्यसाई चिदंबरा। जय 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 करुणाकरा। जय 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 अखिलेश्वरा। जय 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 गिरीश्वरा। बोलो जय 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 परमेश्वरा। बोलो जय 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 परमेश्वरा। गुरु विष्णु गुरुदेवो महेश्वरा। जय जय जननी साई जननी अम्बे भवानी जय जय जननी साई जननी अम्बे भवानी जय मां जय साई भवानी जय जय जननी साई जननी अम्बे भवानी सिंहवाहिनी त्रिशूलधारिणी अम्बे भवानी सिंहवाहिनी त्रिशूलधारिणी अम्बे भवानी जय जय जननी साई जननी परति निवासिनी साई भवानी साई भवानी जय जय जननी साई जननी अम्बे भवानी सिंहवाहिनी त्रिशूलधारिणी अम्बे भवानी सिंहवाहिनी त्रिशूलधारिणी अम्बे भवानी जय जय जननी साई जननी परति निवासिनी जय साई भवानी सत्य साई भवानी जय जय जननी साई जननी अम्बे भवानी
జటాధర గౌరీ శంకర గిరిజామన రమణ రామ శ్రీరామచంద్ర జయ జయ రామ రామ శ్రీరామచంద్ర జయ జయ రామ శ్రీరామచంద్ర జయ జయ రామ గోవింద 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 గోపాల నందన రాధే గోవింద గోవింద గోపాల నందలాల్ గోవింద గోవింద గోపాల నందలాల్ రాధే గోవింద గోవింద గోపాల నందలాల్ కృష్ణ గోవింద గోవింద గోపాల నందన రాధే గోవింద గోవింద గోపాల నందలాల్
नंदन राधे गोविंद गोपाल नंदन जय हो साई राम जय हो साई राम जय हो साई राम जय हो साई राम करुणा सिंधु राम साई भक्ति पुरीश्वर राम जय हो साई राम जय हो साई राम त्रेता युग में राम साई द्वापर युग में श्याम राम तो ही रहमान साई सबका है भगवान कलियुग के अवतार साई भक्ति पुरीश्वर राम कलियुग के अवतार साई भक्ति पुरीश्वर राम जय हो साई राम जय हो साई राम त्रेता युग में राम साई द्वापर युग में श्याम राम तो ही रहमान साई सबका है भगवान कलियुग के अवतार साई भक्ति पुरीश्वर राम कलियुग के अवतार साई भक्ति पुरीश्वर राम जय हो साई राम जय हो साई राम ओम नमः शिवाय नमो नारायण ओम नमः शिवाय नमो नारायण
सुखिनो शांति शांति शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की।